सुप्रभातं, नमो नमः। भवतां सर्वेषां स्वागतम्। अनुवर्तयामः अस्माकं पठनं। मङ्गलश्लोकेन आरम्भः। ॐ ब्रह्मा रुद्रकुमारः हरिवरुणयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यौ सरस्वती उदधियुगनगाः वायुर्विभुजङ्गाः सिद्धा नद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च। मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः। सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्म इदं तन्त्रैः पञ्चभिः एतत् चकार सुमनोहरं शास्त्रम्। गतवर्गे सज्जनदुर्जनयोः मैत्री कथं भवति इति अत्र उदाहरणमासीत्। छाया इव पूर्वाह्ने प्रातःकाले छाया कथं भवति, क्रमशः क्षीणा भवति। आरम्भे दीर्घा छाया भवति, क्षयिणी क्रमेण इति आरम्भगुर्वी क्षयिणी क्रमेण। आरम्भगुर्वी क्षयिणी क्रमेण इति दृश्यते किल महोदय? आं दृश्यते महोदय। अस्तु अस्तु, धन्यवादः। आरम्भगुर्वी क्षयिणी क्रमेण लघ्वी पुरा वृद्धिमती च पश्चात्। पुरा परन्तु आरम्भे एवं भवति, परन्तु पश्चात् कथं भवति, दिनस्य पश्चात् कथं भवति छाया इत्युक्ते लघ्वी पुरा भवति, वृद्धिमती क्रमशः भवति क्रमेण इति। दिनस्य पूर्वार्ध परार्ध भिन्ना छाया यथा छाया इव मैत्री खल सज्जनानां। खलस्य सज्जनस्य, खलस्य इत्युक्ते दुर्जनस्य, प्रातःकाले पूर्वं पूर्वाह्ने यथा भवति छाया तथा सज्जनानां क्रमशः मैत्री वर्धमाना भवति मैत्री इति दृष्टवन्तः वयं गत तदनन्तरं तत् साधुः अहम् अपरं त्वां शपथादिभिः निर्भयं करिष्यामि। तत् साधुरहम् अपरं त्वाम् एवम् उक्त्वा लघुपतनकः वदति पुनः अपरं च न केवलं तत्, अपरं त्वाम् अहं शपथादिभिः निर्भयं करिष्यामि। इदानीं लघुपतनः काकः वदति, हिरण्यकं वदति, मूषकं वदति, चिन्ता मास्तु, अस्माकं मैत्री सम्यक् एव भवति, शपथादिभिः निर्भयं करिष्यामि त्वाम् इति वदति। तदानीं मूषकः हिरण्यकः वदति, सः आह न मे अस्ति ते शपथैः प्रत्ययः। प्रत्ययः इत्युक्ते विश्वासः। तव शपथैः मम विश्वासः एव नास्ति इति वदति। शपथेन विश्वासः एव नास्ति मम इति उक्त्वा पुनः किं भवति, निर्भयं करिष्ये न मे अस्ति ते शपथैः प्रत्ययः उक्तं च शपथैः सन्धितस्यापि न विश्वासं व्रजेत् रिपोः। श्रूयते शपथं कृत्वा वृत्रः शक्रेण सूदितः। वृत्रः इति वृत्रासुरः राक्षसः भवति। शपथं कृत्वा एव शक्रः मारयति तं वृत्रासुरम् असुरम्। एवं तत्रापि शपथेन सन्धितस्यापि शत्रुः म्रियते खलु। अतः विश्वासं कदापि न कुर्यात् इति, विश्वासः कदापि न कुर्यात् इति, विश्वासं कदापि तथा न कर्तव्यः इति वदति। शपथैः सन्धितस्यापि न विश्वासं व्रजेत् रिपोः शत्रोः तथा विश्वासं न कुर्यात् इति वदति। श्रूयते शपथं कृत्वा वृत्रः शक्रेण स्तुतितः एतत् अपि वयं दृष्टवन्तः गतवर्गे। इदानीम् अग्रे गच्छामः। विश्वासस्य किं वैशिष्ट्यम् इत्युक्ते विश्वासं विना शत्रुः देवानामपि न सिद्ध्यति। इत्युक्ते देवानामपि शत्रुं प्राप्य मारयामि इति देवाः चिन्तयन्ति चेत् तत्र विश्वासं विना शत्रूनपि प्राप्तुं न प्रभवन्ति देवाः अपि। इत्युक्ते विश्वासः बहु मुख्यः इति अर्थः अस्ति। विश्वासं विना शत्रुः देवानामपि न सिद्ध्यति। विश्वासात् त्रिदशेन्द्रेण दितेः गर्भः विदारितः। पूर्वं दितिः सा विश्वासं करोति, एषः इन्द्रः मम सेवां करोति इति विश्वासं करोति। तदनन्तरं तस्य गर्भस्य विदारणं करोति सः। इत्युक्ते अतः एव तस्य नो चेत् शत्रुः गर्भे गर्भात् प्रसवति इति पुराणकथा अस्ति। तथा एवं विश्वासं न व्रजेत् इति अत्र सारांशः हिरण्यकस्य। इदानीम् अन्यच्च बृहस्पतेरपि प्राज्ञः तस्मात् नैव अत्र विश्वसेत् य इच्छेत् आत्मनः वृद्धिम् आयुष्यं च सुखानि च। अत्र किमस्ति, पूर्वम् एतावत् उक्त्वा विश्वासं न कुर्यात् इति एतावत् उक्त्वा पुनः अत्र वदति अन्यच्च यदि यः कश्चित् आत्मनः वृद्धिम् इच्छति वा अथवा आयुष्यं दीर्घायुषु तत् इच्छति वा अथवा सुखानि इच्छति वा जीवने, यदि इच्छति चेत् प्राज्ञः, कश्चित् प्राज्ञः पण्डितः, यः प्राज्ञः अस्ति, यः बुद्धिमान् अस्ति, सः आत्मनः वृद्धिम् इच्छति चेत्, आयुष्यं सुखानि च इच्छति चेत् बृहस्पतेः अपि न विश्वसेत्। इत्युक्ते कस्यचित् अपि न विश्वसेत्। बृहस्पतिः अपि भवतु सः प्राज्ञः, बृहस्पतेः अपि तस्यापि विश्वासं न कुर्यात्, विश्वासं न व्रजेत् इति वदति। एवं विश्वासस्य लघुपतनः वदति मैत्री इष्यते इति सः वदति, एषः वदति न विश्वासं व्रजेत् इति एषः वदति। एवं संवादं भवति अत्र लघुपतनक हिरण्यकयोः संवादम् अत्र अग्रे। तथा च पुनः विश्वासं करोति चेत् कथं भवति इति अत्र पुनः एकम् उदाहरणं भवति। सुसूक्ष्मेण अपि रन्ध्रेण प्रविश्य अभ्यन्तरं रिपुः नाशयेच्च शनैः पश्चात् प्लवं सलिलपूर्ववत्। प्लवः इत्युक्ते नौका, प्लवः इत्युक्ते जले प्लवति, जले नौका अपि चलति किल, परन्तु नौकायां यदि सूक्ष्ममपि रन्ध्रं भवति, छिद्रं भवति चेत् तत्र तस्मिन्नेव जलं प्रविश्य किं भवति, शनैः शनैः, रन्ध्रं किञ्चिदेव अस्ति, अहं जले गच्छामि इति न भवति किल। नौकायाः सुसूक्ष्मरन्ध्रमपि जलं शनैः शनैः पश्चात् प्लवं सलिलपूर्ववत् नाशयति एव किल। अतः रिपुः अपि तथैव सुसूक्ष्मेण अपि रन्ध्रेण प्रविश्य किञ्चिदपि विश्वासं यदि भवति चेत् शत्रुः अपि तथैव लूप्होल् पश्यति इति अर्थः अस्ति। लूप्होल् दृष्ट्वा शत्रुः अपि मारयति। अतः कस्यचित् अपि विश्वासं न कुर्यात् इति मूषकः वदति। सुसूक्ष्मेण अपि रन्ध्रेण प्रविश्य अभ्यन्तरं रिपुः नाशयेत् शनैः शनैः पश्चात् प्लवं सलिलपूर्ववत् इति। एवम् एतावत् वयं दृष्टवन्तः। अत्र पश्यन्तु भाष्यमध्ये अपि अस्ति दितेः त्रिदशेन्द्रेण इन्द्रेण दितेः दैत्यमातुः गर्भः विदारितः विनाशितः प्राज्ञः पण्डितः य आत्मनः वृद्धिम् इत्युक्ते अभ्युदयं सुखानि आयुष्यं जीवनम् इच्छेत् सुसूक्ष्मेण स्वल्पेन रन्ध्रेण छिद्रेण आभ्यन्तरं मध्ये प्रविश्य, तत् यत्र रन्ध्रं भवति तत्र मध्ये प्रविश्य शनैः शनैः नाशयेत्। यथा सलिलपूरः जलप्रवाहः प्लवम् इत्युक्ते नौका विनाशयति इति एतावत्। अग्रे न विश्वसेत् विश्वस्ते विश्वस्ते न विश्वसेत् विश्वासात् विश्वासात् भयम् उत्पन्नं मूलानि अपि निकृन्तति। अत्र किमस्ति, विश्वस्ते इत्युक्ते विश्वस्तः इत्युक्ते विश्वसनीयः जनः यः भवति तस्मिन् न विश्वसेत्। क्षम्यताम्, अत्र अविश्वस्तः इति अस्ति। अविश्वस्तः इत्युक्ते न विश्वसनीयः, अविश्वस्तः न विश्वसेत्। तस्मिन् यः न विश्वसनीयः तस्मिन् अविश्वस्ते इत्युक्ते तस्मिन् न अविश्वसनीयः यः भवति तस्मिन् न विश्वसेत्। तत् वयं जानीमः, परन्तु अग्रे वदति विश्वस्ते अपि न विश्वसेत् इति वदति। यदि विश्वसनीयः भवति तस्मिन् अपि अधिकं न विश्वासं कुर्यात् इति वदति। इत्युक्ते कस्यचिदपि विश्वासं न करोतु इत्येव अर्थः अस्ति। पुनः अविश्वस्ते तु न विश्वसेत्, न विश्वसेत् अविश्वस्ते, विश्वस्ते अपि न विश्वसेत् पुनः, एवमस्ति। विश्वासात् किं भवति चेत् भयम् उत्पन्नं भवति, पुनः मूलानि अपि निकृन्तति। इत्युक्ते विश्वासं प्राप्य सर्वं सुखेन यदि भवन्ति तत्र मूलानि अपि डेञ्जर् भवति इति अर्थः। मूलानि अपि निकृन्तति इत्युक्ते सर्वं तत्र नश्यति इति। भाष्यमध्ये अपि पश्यन्तु। अत्र पश्यन्तु। अत्र मूलानि आधाराणि निकृन्तति इत्युक्ते विदारयति इति अर्थः। अस्तु, अग्रे गच्छामः। न बध्यते, इदानीं न विश्वसेत् अविश्वस्ते विश्वस्ते अपि न विश्वसेत् उक्त्वा किमर्थं तथा चेत् किमर्थं न कस्यचिदपि विश्वासं न कुर्यात् इति किमर्थं चेत् न वध्यते, न वध्यते इत्युक्ते न म्रियते न मार्यते इति अर्थः। हि अविश्वस्तः, यदि अविश्वस्तः भवति दुर्बलः अपि बलोत्कटैः न वध्यते। विश्वासं न विश्वसनीयः कुत्रचिदपि न विश्वसनीयः इति विश्वासं न करोति चेत् किं भवति, सः अविश्वस्तः दुर्बलः अपि बलोत्कटैः न वध्यते। इत्युक्ते वधनं, वधः इत्युक्ते मरणं, मारयति चेत् निहन्ति इति अस्ति किल, वधः मरणं प्राप्य इत्यादि भवति किल, तत्र जीवनाशनम् इति भवति। दुर्बलः अपि यः अविश्वस्तः भवति पार्श्वे बलोत्कटाः जनाः आगच्छन्ति चेत् विश्वासं न करोति चेत् तस्य वधः कर्तुं न शक्नुवन्ति बलोत्कटाः। तथैव यदि विश्वस्तः भवति सः तस्य किं भवति, आशु सः विश्वस्तः वध्यते इति अर्थः अस्ति। विश्वस्ताः तु आशु वध्यन्ते बलवन्तोऽपि दुर्बलैः। यदि विश्वस्तः बलवान् अस्ति चेत् दुर्बलैः शीघ्रमेव वध्यते सः विश्वस्तः इति अस्ति। एवं तदर्थं कदापि विश्वासं न कुर्यात् इत्येव पुनः पुनः एतदेव वदति। प्रत्येकस्मिन् श्लोके सारम् एतदेव अस्ति। भाष्यमध्ये अपि पश्यामः। दुर्बलः इत्युक्ते निर्बलः, मदोत्कटैः इत्युक्ते बलगर्वितैः, तावदेव अस्ति अत्र। अस्तु, अग्रे गच्छामः। अग्रे सुकृत्यम् इदानीं सारांशं वदति अत्र। त्रयः नीतिशास्त्रज्ञः पुराणकाले तेषां मतम् अत्र सारांशरूपेण वदति। किं चेत् विष्णुगुप्तः इत्युक्ते चाणक्यः, चाणक्यनीतिशास्त्रम् अस्ति किल, तत्र किं भवति चेत् मित्रप्राप्तिविषये, मैत्रीप्राप्तिविषये किं वदति, सुकृत्यम् इत्युक्ते सम्यक् कार्यं कृत्वा मैत्री यथा मैत्री प्रापणं भवति, टीम् वर्क् इति वयं वदामः किल, टीम् वर्क् माध्यमेन मैत्री प्राप्यते इति चाणक्यः नीतिशास्त्रे वदति इति एकं। भार्गवस्य किं वदति सः इत्युक्ते मित्रप्राप्तिः मुख्यम् इति सः वदति। भार्गव इत्युक्ते शुक्राचार्यः, शुक्राचार्यः तस्यापि नीतिशास्त्रमस्ति, तत्र मित्राप्तिः इति तस्य। बृहस्पतिः किं वदति चेत् अविश्वासः एव नीतिशास्त्रं वदति सः। इत्युक्ते एवं त्रिधा भवति नीतिसन्धिः। इत्युक्ते सन्धिः इत्युक्ते यत्र सन्धिः इत्युक्ते that partnership, where that partnership takes place is by teamwork. So there is certain task we have to do, so there is the partnership, sandhi tatra bhavati. Tat Chanakya niti. Shukracharya kim bhavati, wherever the partnership is, the friendship is the way to accomplish that is, that he says. Brihaspati, what is this is, wherever partnership is, never believe anything iti saha. Evam niti sandhi tridha sthitaha iti सारांशम् अत्र भवति। अत्र पश्यन्तु, भाष्यमध्ये अपि अस्ति। सुकृत्यं यथोचित उपायकरणं। सुकृत्यम् इत्युक्ते इत्युक्ते पुण्यकार्यं, यथोचित उपायकरणं, परस्परसहायकरणम् इति तादृशेन सन्धिः भवति इति विष्णुगुप्तस्य इत्युक्ते चाणक्यस्य इति अत्र अस्ति, चाणक्यस्य विष्णुगुप्तस्य। पुनः भार्गवस्य इत्युक्ते शुक्रस्य, शुक्राचार्यस्य। मित्राप्तिः मैत्रीकरणं तेन सन्धिः इति सः वदति। बृहस्पतेः इत्युक्ते सुराणां गुरुः, सुरगुरोः अविश्वासः, विश्वास अभावः एव तत्र नीतिसन्धिः, नीतिसम्बन्धः इति नयं मार्गः इति कथितः। स्थितः इत्युक्ते कथितः, त्रिधा स्थितः इत्युक्ते त्रिधा उच्यते इति। एवम् एतावत् वयं दृष्टवन्तः। अस्तु, अग्रे गच्छामः। एवं तथा च महतापि अर्थसारेण यो विश्वसिति शत्रुषु भार्यासु सुविरक्तासु तदन्तं तस्य जीवनं जीवितम् इत्युक्ते अत्र पश्यन्तु, अर्थसारेण, अर्थसारेण इत्युक्ते द्रव्यबलेन, इत्युक्ते धनबलेन, यदि महता अपि धनबलेन यदि अत्र पश्यन्तु विरक्तासु इत्युक्ते स्वस्मिन् विरक्तासु इत्युक्ते भार्यासु, एवं यदि यावत् विश्वासं न करोति तावदेव जीवितं भवति। यदि विश्वासं करोति चेत् तत्र जीवितस्य अन्तमेव भवति, तदन्तं तस्य जीवितम् इति अस्ति। विश्वासं करोति चेत् तत्रैव तस्य जीवनस्य अन्तम् इति वदति। तावत् विश्वासं न कुर्यात् इत्येव पुनः पुनः अत्र उच्यते। महता अपि अर्थसारेण, महता अपि धनबलेन यो विश्वसिति शत्रुषु अथवा भार्यासु सुविरक्तासु इत्युक्ते अत्र भाष्यमध्ये अपि अस्ति, विरक्तासु परपुरुष अनुरक्तासु इति। तत् श्रुत्वा लघुपतनकः अपि किं करोति, एतावत् पर्यन्तं मूषकः वदति, हिरण्यकः वदति। इदानीं लघुपतनकः चिन्तयति अत्र। एतत् श्रुत्वा लघुपतनकः अपि किं चिन्तयति चेत् निरुत्तरः चिन्तयामास। निरुत्तरः इत्युक्ते किं वक्तव्यम् इति अपि न जानाति इदानीम्। आश्चर्यम् इव निरुत्तरः भवति इत्युक्ते अग्रे किमपि वक्तुं न शक्नोति। आहा, आश्चर्यमेव प्राप्नोति। मूषकस्य हिरण्यकस्य पदानि अहो बुद्धिप्रागल्भ्यम् अस्य इति वदति। इत्युक्ते प्रशंसति एषः लघुपादनतनकः हिरण्यकं प्रशंसति। अहो बुद्धिप्रागल्भ्यम् अस्य नीतिविषये, नीतिविषये अस्य पाण्डित्यं बहु सुष्ठु अस्ति इति लघुपतनकः उक्त्वा, अथवा तदन्तं विश्वासं करोति। भाष्यमध्ये अपि पदानि पश्यामः वयम्। तत् श्रुत्वा लघुपतनकोऽपि निरुत्तरश्चिन्तयामास अहो बुद्धिप्रागल्भ्यम् अस्य नीतिविषये अथवा अथ एव, क्षम्यताम्, अत्र अथवा अतः एव, अथवा अतः एव इति अस्ति अत्र, तदेव सन्धि कथम् इति अहं पश्यन् अस्मि। अथवा अतः एव अस्य उपरि मैत्री पक्षपातः, तदर्थमेव मम अतः एव मैत्री पक्षपातः, तस्मिन् एतस्य बुद्धिबलं सुष्ठु अस्ति इति कारणात् एव मम मैत्री पक्षपातः अस्ति खलु इति चिन्तयति लघुपतनक। अत एव अहं मैत्रीम् इच्छामि, एषः बुद्धि पण्डितः इति, ज्ञानवान् इति एषः चिन्तयति लघुपतनकः। अत्रापि पश्यन्तु भवन्तः, बुद्धिप्रागल्भ्यं, बुद्धिप्रागल्भ्यम् इत्युक्ते बुद्धिप्रागल्भ्यम् इत्युक्ते बुद्धेः नैपुण्यं, मैत्रीपक्षपातः इत्युक्ते मैत्रीकरण उत्साहः। सः लघुपतनकः किल, किमर्थम् अहं मैत्रीकरणे उत्साहः अस्मि इत्युक्ते एषः बुद्धिमान्। अग्रे गच्छामि। अहो बुद्धिप्रागल्भ्यम् अस्य नीतिविषये अथवा अतः एव अस्य उपरि मैत्रीपक्षपातः सः आह भो हिरण्यक। सः आह इत्युक्ते हिरण्यक लघुपतनकः आह। किं वदति लघुपतनकः? भो हिरण्यक सतां साप्तपदं मैत्रम् इति आहुः विबुधा जनाः। पण्डिताः जनाः किं वदन्ति? सज्जनानां साप्तपदं यदि मिलित्वा साप्तपदम् इत्युक्ते अर्थद्वयमस्ति। सप्तवाक्यानि परस्परं यदि वार्तालापं कुर्वन्ति, गोष्ठीं कुर्वन्ति इत्युक्ते स्थित्वा सप्तवाक्यानि यदि परस्परं वदन्ति चेत् तत्र मैत्री भवति इति एकः बुधजनाः वदन्ति। पुनः साप्तपदम् इत्युक्ते सप्तपदानि परस्परं मिलित्वा चलनं कुर्वन्ति, सप्तपदानि सप्तपदं चलनं कुर्वन्ति चेत् तत्रापि मैत्री भवति इति शास्त्रे उक्तम् इति सतां सज्जनानां साप्तपदं मैत्रम् इति आहुः विबुधाः जनाः। तस्मात् इदानीम् आवयोः किम् अभवत्? वार्तालापगोष्ठी अभवत् किल। इत्युक्ते कथासु विविध एवम् अहं चिन्तयामि एवम् अहं चिन्तयामि इति परस्परं वार्तालापः अभवत्। अतः सप्तवाक्यानां परस्पर विचारविनिमयम् आसीत्। अतः अस्माकं मैत्री अस्ति एव इति वदति। सतां साप्तपदं मैत्रम् इत्याहुः विबुधाः जनाः तस्मात् त्वं मित्रतां प्राप्तः। अतः एव भवान् मम अपि मित्रतां प्राप्तः एव, वचनं मम तत् शृणु, मम वचनं शृणु इति वदति। अत्रापि पश्यन्तु भाष्यमध्ये। विबुधाः इत्युक्ते बुद्धिमन्तः, सख्यं मित्रत्वं, साप्तपदीनं, सप्तपदीनम् इत्युक्ते सप्तभिः पदैः गमनेन उत्पाद्यं, सप्तभिः पदैः सह गमनैः, सप्तभिः वाक्यैः वा इति पश्यन्तु किल। सप्त पदैः सह गमनैः, सप्तभिः पदैः सह गमनैः अथवा सप्तभिः वाक्यैः वा समुत्पद्यते इति एका एवमस्ति। स्पष्टं किल सप्तपदीनम् इत्युक्ते किम्? आलापः इत्युक्ते सम्भाषणम् एवं। तर्हि तत् मम वचनं शृणु इति उक्त्वा एषः लघुपतनकः वदति, दुर्गस्थेनापि त्वया मया सह नित्यमेव आलापः। आलापः इत्युक्ते अत्र अस्ति किल, आलापः इत्युक्ते सम्भाषणं, परस्पर सम्भाषणं, परस्पर आलापं, परस्पर गोष्ठी। गोष्ठी इत्युक्ते एवमेव अस्माकमपि इदानीं परस्पर चर्चा अस्ति किल नीतिशास्त्रविषये, तदपि आलापः एव, तदपि गोष्ठी एव अस्माकमपि। तथा दुर्गस्थेन अपि त्वया इत्युक्ते यदि हिरण्यकः दुर्गस्थः भवति, दुर्गे भवति, हिरण्यकेन दुर्गस्थेन अपि त्वया मया सह नित्यमेव आलापः गुणदोषसुभाषितगोष्ठी कथाः इत्युक्ते गुणः कः दोषः कः इति सुभाषितेषु भवन्ति किल, गुणदोषसुभाषितगोष्ठी, तादृशसुभाषितानां पठनेन इत्युक्ते गुणाः के दोषाः के इति विचिन्त्य वयं तादृश गोष्ठी कथाः श्रुत्वा सर्वदा तथा कर्तव्या इति वदति। यदि एवं न विश्वसिति, न विश्वसिषि, यदि भवान् विश्वासं न करोति चेत्, यदि एवं न विश्वासं करोति चेत् तर्हि भवान् दुर्गस्थ एव भवतु, दुर्गे एव भवतु। इत्युक्ते क्षेमं, यत्र सुखमस्ति, यत्र सेफ्टि भवति, यत्र तत्रैव भवतु। दुर्गस्थेनापि तथापि मैत्रीम् अहम् इच्छामि इति एतावत् वदति लघुपतनकः। इदानीं स्पष्टमस्ति किल, विश्वासं करोति चेत् न करोतु, परन्तु दुर्गस्थेनापि त्वया मया सह नित्यमेव आलापः इत्युक्ते कीदृशः कथाः, कीदृशकथाः इत्युक्ते गोष्ठीकथाः इत्युक्ते अस्माकं गोष्ठी, कीदृशी गोष्ठी इत्युक्ते सुभाषितकथा, सुभाषितवाक्येषु गुणः कः दोषः कः इत्यादि विचिन्त्य तादृशकथाः सर्वदा कर्तव्याः। यदि एवं न विश्वसिषि, यदि विश्वासं न करोति, तत् श्रुत्वा इदानीं तादृशवाक्यं श्रुत्वा हिरण्यकः किं चिन्तयति, हिरण्यकः अपि व्यचिन्तयत् विदग्धवचनः अयं दृश्यते इत्युक्ते भाषणपटुः पण्डितः एषः इति चिन्तयति। विदग्धवचनः अयं दृश्यते इत्युक्ते हिरण्यकः अपि विदग्धवचनः अत्र अस्ति, दर्शयामि। हा, विदग्धवचनः भाषणपटुः इति अस्ति। विदग्धवचनः अयं दृश्यते लघुपतनकः इति चिन्तयति एषः हिरण्यकः। पुनः एषः सत्यवाक्यः च इति वदति, सत्यवाक्यश्च विदग्धवचनः अयं लघुपतनकः। तत् तस्मात् कारणात् युक्तम् अनेन मैत्रीकरणम्। मूषकः अपि हिरण्यकः अपि चिन्तयति इदानीं एषः विदग्धवचनः सत्यवाक्यः अतः युक्तमेव अनेन मैत्रीकरणं युक्तमेव इति चिन्तयति। एवम् एतयोः संवादमध्ये अस्माकं ज्ञानं भवति इत्युक्ते मैत्रीकरणज्ञानं, मित्रप्राप्तेः नीतिशास्त्रं किम् अस्ति इति स्पष्टं भवति अस्माकम्। अग्रे। परन्तु एकं कण्डिशन् वदति, एकं नियमः कण्डिशन् वदति एषः हिरण्यकः। परं कदाचित् मम दुर्गे चरणपातः अपि न कार्यः। Don't put your feet inside my home इति वदति। इत्युक्ते I still don't trust इत्येव वदति। परं कदाचित् मम दुर्गे चरणपातः अपि न कार्यः। Never enter. चरणपातः इत्युक्ते पाद स्थापनं, चरणम् इत्युक्ते पाद, पातः इत्युक्ते स्थापनं। तत्र बिले बिलं भवति किल, मूषकस्य गृहं बिलम् इव भवति किल, तत्र अन्तः कदाचित् न आगन्तव्यः इति। किमर्थं चेत् भीतभीतः पुरा शत्रुः मन्दं मन्दं विसर्पति। प्रथमं शत्रुः भीतः भीतः एव मन्दं मन्दम् आगच्छति भूमौ प्रहेलया, तदनन्तरं लीलया खेलया, तदनन्तरं किं करोति, पश्चात् जारहस्तः अङ्गनासु इव। जारहस्तः अपि इत्युक्ते वञ्चकः किं करोति, अङ्गनासु इत्युक्ते स्त्रीजनेषु जारहस्तः अपि तथैव प्रथमं भीतभीतः एव करोति, तदनन्तरं जनानां नाशमेव चिन्तयति। इत्युक्ते दुर्जनः तथैव चिन्तयति इति कृत्वा सः वदति। अत्र भाष्यमध्ये अपि पश्यन्तु, यथा जारहस्तः इत्युक्ते जारस्य परस्त्रीगमनतत्परस्य हस्तः करः अङ्गनासु परस्त्रीषु भीतभीतः पुरा मन्दं मन्दं विसर्पति चलति, पश्चात् प्रहेलया इत्युक्ते पश्चात् त्वरया चलति इति। तथैव शत्रुः आदौ भीतभीतः भयात् भीतः सन् मन्दं मन्दं विसर्पयति इति, विसर्पति इति भाष्यमध्ये अपि दृष्टम्। अग्रे तत् श्रुत्वा वायसः इत्युक्ते काकः, काकः किं वदति, भद्र ओ मित्र, हे कल्याण चिन्तक, कल्याणं यत् चिन्तयति सः अन्येषां सः भद्र, एवं भवतु, तथैव भवतु, अहं न आगच्छामि अन्तः, भवतः गृहे न आगच्छामि, गृहस्य अन्तं न प्रविशामि। ततः प्रभृति इत्युक्ते तदारभ्य, तस्मात् कालात् इति अर्थः, तस्मात् कालात् आरभ्य ततः प्रभृति, ततः प्रभृति द्वौ तौ, तौ द्वौ इत्युक्ते कौ, हिरण्यपतकः पुनः हिरण्यकश्च, द्वौ एतौ अपि किं कुरुतः इत्युक्ते किं कथं तिष्ठतः इत्युक्ते सुभाषितगोष्ठी सुखम् अनुभवन्तौ तिष्ठतः। कथं तौ तिष्ठतः इत्युक्ते सुभाषितगोष्ठी, गोष्ठी इत्युक्ते गुणदोष विचारः, विचारविनिमयः, तत् वार्तालापं कृत्वा सुखम् अनुभवन्तौ एतौ। इदानीं क्रमशः किं भवति, परस्परं कृतोपकारौ कालं नयतः। परस्परम् उपकारम् इत्युक्ते तस्य उपकारम् एषः करोति, एतस्य उपकारम् अन्यः करोति, एवं परस्परम् उपकारं कृत्वा कालं नयतः एतौ उभौ। स्पष्टं किल एतावत्। लघुपतनकः अपि कथमिति चेत् लघुपतनकः अपि मांसशकलानि इत्युक्ते खण्डानि, मेध्यानि, मेध्यानि इत्युक्ते रुचिकर आहारपदार्थानि इति अर्थः, मेध्यानि इत्युक्ते। बलिशेषाणि इत्युक्ते यत्र यत्र आहारं जन्तु शेषं भवति, बलिशेषं भवति, यत्र अवशिष्टं यत् भोजनं भवति तत् सर्वम् अन्यानि वात्सल्याहृतानि इत्युक्ते वात्सल्येन आहृत्य ददाति, मूषकाय ददाति एषः काकः लघुपतनकः। पुनः हिरण्यकः अपि पक्वान्नविशेषाणि अपि हिरण्यकार्थम् आनयति। कः लघुपतनकः किं करोति, एतत् सर्वं करोति इत्युक्ते उपकारं, मित्रस्य उपकारं, भोजनानि, मेध्यानि, अवशिष्टानि भोजनानि, वात्सल्य आहृतानि, पक्वान्नविशेषाणि इत्युक्ते सम्यक् यत् पक्वान्नं भवति तत्सर्वं हिरण्यकार्थम् इत्युक्ते हिरण्यकाय आनयति, हिरण्यकार्थम् आनयति। हिरण्यकः अपि तण्डुलान् आनयति, अन्याश्च भक्ष्यविशेषान् लघुपतनकार्थम् इत्युक्ते लघुपतनकाय रात्रौ आहृत्य तत् कालायातस्य अर्पयति। तत् काला आयातस्य इत्युक्ते तत् कालसदृशं यत् यत् आयाति आयातस्य विषयस्य अर्पयति, तत् अर्पयति अथवा युज्यते। द्वयोरपि एतत्, एतत् द्वयोरपि इदानीं सुभाषितं। कथं प्रीतिलक्षणं कथं वर्धते, द्वयोः जनयोः मध्ये प्रीतिलक्षणं कथं वर्धते चेत् यदा यदा ददाति, प्रतिगृह्णाति, गुह्यमाख्याति इत्युक्ते sharing a secret, पृच्छति, if some news they want to ask a news, they confide in an individual, पृच्छति, भुङ्क्ते, so together they eat, भोजयते, पुनः भोजयति, एवं षड्विधं प्रीतिलक्षणं भवति। So one is gifts, giving some gifts. प्रतिगृह्णाति इत्युक्ते like welcoming, प्रतिगृह्णाति एकम्, अत्र पश्यामः एकमेकं बहवः अर्थाः सन्ति अत्र, सम्यक् भवति अत्र। पक्वान्नविशेषाणि गोष्ठीकरणस्य अस्ति अत्र, पश्यन्तु। तत् काल सद्यः तत् काल एव अस्तु। ददाति, प्रतिगृह्णाति, स्वीकरोति, प्रतिगृह्णाति स्वीकरोति, गुह्यम् आख्याति तृतीयम् एतत्, पृच्छति, भुङ्क्ते, भोजयते चैव, एवं षड्विधं प्रीतिलक्षणं भवति इति अस्ति। पुनः नोपकारं विना प्रीतिः कथञ्चित् स्यात्, कथञ्चित् कस्यचित् भवेत्, कथञ्चित् कस्यचित् भवेत्। उपयाचित दानेन यतः देवाः अभीष्टप्रदाः, अभीष्टदाः इति अस्ति। इदानीं किं वदति अत्र, उपकारं विना कुत्र भवति प्रीतिः इति वदति। इत्युक्ते उपकारं कृत्वा एव प्रीतिं जनयामः परस्परम् इति। उपकारं विना न प्रीतिः कथञ्चित् कस्यचित् भवेत्, कदापि न भवेत्, कस्यचित् वा कथञ्चित् वा उपकारं विना प्रीतिः न कथञ्चित् भवेत्, कस्यचित् भवेत्। उपयाचित दानेन, gifts like coconut, puja, in the time of puja what happens is bhaktah kim karoti, I will give you a coconut, you give me money to build a home iti vadati. इत्युक्ते देवं प्रार्थयति, एकम् उदाहरणमस्ति तथा। इत्युक्ते उपयाचित दानेन इत्युक्ते गिफ्ट् ददाति, किञ्चित् गिफ्ट् ददाति। ईवन् देवाः अपि अभीष्टदाः भवन्ति, देवाः अपि तत् दृष्ट्वा ओहो एषः दानं करोति मम इति, मम उपकारं करोति इति दृष्ट्वा देवाः अपि अभीष्टदाः इत्युक्ते प्रीतिं ते अपि, they also like their devotees. किमर्थं चेत् उपयाचित दानेन। So the summary here is upakaram is very important to please even the gods also इति अर्थः अस्ति। उपकारं विना प्रीतिः कथञ्चित् कस्यचित् न भवेत्, अतः उपयाचित यतः उपयाचित दानेन यतः देवाः अपि अभीष्टदाः इत्युक्ते फलप्रदाः, इष्टफलप्रदाः भवन्ति ते अपि तथैव प्रीतिं प्राप्य भक्तस्य अभीष्टफलं ददति ते देवाः। अस्तु, तावत् प्रीतिः भवेत् लोके यावत् दानं प्रदीयते। So here danam is important इति एकमस्ति, the wonder of danam. Danam, little gifts you give, how you make wonders of priti. Tavat priti bhavet loke yavat danam pradiyate. How much ever you give to someone, that much only there is the likeness, priti. Tavat priti bhavet loke yavat danam pradiyate. Because even vatsaha, lagu balaha, kshirakshayam drishtva mataram api parityajati. Yada mata kshiram dadati, tada pritim prapya balaha, lagu balaha api pritim prapnoti. Yada kshirakshayam bhavati, kshirasya samapti bhavati, tada mataram api parityajati iti ashcharyam tat. Tavat pritihi bhavati. Atah loke tavat pritihi bhavati yavat danam pradiyate iti ekam. Punaha danasya mahatmyam atra vadati. Pashya danasya mahatmyam sadyah pratyayakarakam. Ityukte pratyayakarakam ityukte vishwasam janayati. Yatra danam bhavati tatra सद्यः विश्वासं जनयति इत्युक्ते शत्रुत्वं तत्र निर्गच्छति, शत्रुत्वं न भवति तत्र। यत् प्रभावात् अपि द्वेषी मित्रतां याति तत्क्षणात्। So the wonder of danam is even the enemy becomes quickly dveshi api mitratam prapnoti tatskshanat. Tatskshanat is jhatiti. Immediately, that is the power of danam. Danasya mahatmyam sadyah pratyayakarakam yat prabhavat api dveshi mitratam prapnoti. Bhashyam api pashyama. Upayachita danena abhishta upahara adi pradanena, like coconut ityadi devasya. Abhishta pradaha varadaha bhavanti devaha loke vishve asmin vatsaha govatsaha kshirakshayam dugdakshayam mataram swajaninim api govatsaha tyajati iti. Sadyah tatkale mitratam yati dveshi api mitratam yati tatkale sadyah evam. अग्रे गच्छामः। पुत्रादपि प्रियतरं खलु तेन दानं मन्ये पशोरपि विवेकविवर्जितस्य दत्ते खलेन निखिलं खलु येन दुग्धं नित्यं ददाति महिषी ससुतापि पश्य इति। अत्रापि पश्यन्तु भवन्तः। विवेकवर्जितस्य इत्युक्ते विवेकवर्जितस्य इत्युक्ते डिवॉइड ऑफ विचारशून्यस्य पशोः अपि जन्तोः अपि पुत्रादपि स्वसुतादपि प्रियतरं स्नेहास्पदं भवति येन ससुतापि महिषी निखिलं सम्पूर्णमपि दुग्धं ददाति। तो दानं दानस्य प्रीति कथं भवति चेत् even the पशुः विवेकवर्जितस्य विवेकः यस्य न भवति तस्य पशोः अपि किं भवति for mahishi that buffalo, when you give some grass, you feed grass, so much milk it will give. Putradapi priyataram, the one who is milking the buffalo, mahishi atra asti, mahishi, nityam dadati, nikhilam khalu yena dugdham. So datte khale. So even, so like that, so that's the power of giving. If you give something, then it's so happy, so pleased that putradapi priyataram bhavati. So it is even pleased by, so evam putradapi priyataram khalu tena danam atah danam putradapi priyataram manye pashorapi vivekavarjitasya datte khalenu nikhilam khalu yena dugdham nityam dadati. Dugdham, ददाति महिषी ससुतापि पश्य। सुतः तत्र अस्ति, तथापि अन्यस्य जनस्य कृते तत् दुग्धं ददाति। किं बहुना प्रीतिं निरन्तरां कृत्वा, अग्रे गच्छामि। किं बहुना प्रीतिं निरन्तरां कृत्वा दुर्भेद्यां नखमांसवत् मूषकः वायसश्चैव गतौ कृत्रिम मित्रताम्। इदानीं यदा काकः वा अथवा ईगल् किं कुर्वन्ति, nakha means the nails of lion or all those pashu krura jantavah. ते यदा भोजनं कुर्वन्ति, भोजनं nakha mamsavat, there is so much bond, they get attached so much to their nails, all the food, nakha mamsavat. That is how much their friendship have grown. This Mushaka and Vayasaha, their both friendship have grown so much because of this preetim. They give each other what each other likes. So that danam they give each other, that is how powerful danam is. It's what Kim bahuna pritim nirantaram krutva. Nirantaram is constantly they were so together in friendship. Yatha naka mamsavat, like they were tied like that together. Why this analogy is given naka mamsavat is because they're two different things. Even though they do different things, Vayasaha mushakaha api gatau krutrima mitratam, they made great friendship iti artha. Evam sa mushakaha tadupakara ranjita statha vishwastaha yatha tasya paksha madhye pravishtaha. So this Hiranyakaha yattavan vishwastaha bhavati, it gets so much trusted in the Kakaha, and it even one time goes under its wings also. Now there is no fear anymore. Paksha madhye is under the wings. Pravishtaha means it went under its wings and stayed there. Sarvada eva goshtim karoti, evam vartalapam karoti. Ityukte subhashita goshti, ityukte pandita vachana etat sarvam karoti. Itavat vayam katha samapta bhavati, itavat paryantam. Atha eva atraham बाणचिह्नं कृतवान् अत्र। एतावत् पर्यन्तं कथा समाप्ता भवति। परन्तु एकवारं वयं किं कुर्मः, आद्यतः एकवारं पुनः पठामः एतत् कथां, यतोहि बहु सम्यक् अस्ति एतत्, एतयोः संवादम् अत्र आरभ्य भवति। पुनः एकवारं वयं पठामः एतत्। लघुपतन कोऽपि वायसः सर्वं तं चित्रग्रीव बन्धमोक्षम् अवलोक्य, चित्रग्रीव इत्युक्ते कपोतानां नायकः, चित्रग्रीव बन्धमोक्षम् अवलोक्य विस्मितमनाः व्यचिन्त्यत् अहो बुद्धिरस्य हिरण्यकस्य शक्तिश्च दुर्गसामग्री च तत् ईदृगेव विधिः विहङ्गानां बन्धमोक्षात्मकः इति चिन्तयित्वा लघुपतनः किं करोति, अहं च न कस्यचित् विश्वसिमि यतः अहं चलप्रकृतिश्च तथापि एनं मित्रं करोमि। इत्युक्ते एनम् इत्युक्ते हिरण्यकम्। उक्तं च अपि सम्पूर्णतायुक्तैः कर्तव्याः सुहृदः बुधैः नदीशः इत्युक्ते समुद्रः परिपूर्णः अपि चन्द्रोदयम् अपेक्षते, तथापि नदीशः अपि चन्द्रोदयम् अपेक्षते, तथैव सुहृत् अपेक्षते। एवं संप्रधार्य इत्युक्ते विचिन्त्य बिलद्वारमाश्रित्य, बिलद्वारं समीपम् आगत्य चित्रग्रीववत् इत्युक्ते कपोतनायकवत् शब्देन हिरण्यकं समाहूतवान्। एहि एहि आगच्छ आगच्छ हिरण्यक इति वदति एषः लघुपतनकः। तत् शब्दं श्रुत्वा हिरण्यकः व्यचिन्तयत् किम् अन्योऽपि कश्चित् कपोतः बन्धनशेषः तिष्ठति येन मां व्याहरति। आह च, इदानीम् एतत् हिरण्यकः वदति। इदानीम् आह च इत्युक्ते हिरण्यकः आह, हिरण्यकः आह अत्र भोः को भवान्, इदानीं सः इत्युक्ते लघुपतनकः, अहं लघुपतनकः नाम वायसः, तत् श्रुत्वा विशेषात् अन्तर्लीनकः हिरण्यकः आह। पुनः हिरण्यकः वदति, भोः द्रुतं गम्यताम् अस्मात् स्थानात्, इतः निर्गच्छतु इति। वायसः आह, पुनः वायसः आह, अत्र वायसः आह, अहं तव पार्श्वे मुख्यकार्येण समागतः, गुरुकार्येण समागतः, तत् किं न क्रियते मया सह दर्शनम् इति वदति लघुपतनकः वायसः। हिरण्यकः न मे अस्ति त्वया सह सङ्गमेन प्रयोजनं, किमपि मम प्रयोजनं नास्ति इति वदति। तदानीं लघुपतनकः भोः चित्रग्रीवस्य मया तव सकाशात् पाशमोक्षणं दृष्टं, तेन मम महती प्रीतिः सञ्जाता, तत् कदाचित् ममापि बन्धने जाते तव पार्श्वात् मुक्तिः भविष्यति, तस्मात् कारणात् क्रियतां मया सह मैत्री इति लघुपतनकः वदति। तदा हिरण्यकाः अहो त्वं भोक्ता अहं च भोज्यभूतः, अहं च भोज्यभूतः, तत् का त्वया सह मम मैत्री, कीदृशः तथा कथं भवति मैत्री इति सः। तस्मात् कारणात् गम्यताम्, इतः गम्यतां, निर्गच्छतु इतः, तत् गम्यतां। मैत्री विरोधभावात्मकम् उक्तं च ययोरेव समम्। इदानीं हिरण्यकः वदति तत् सर्वं, ययोरेव समं वित्तं ययोरेव समं कुलं तयोः मैत्री विवाहश्च न तु पुष्टविपुष्टयोः, तथा च यो मित्रं कुरुते मूढः आत्मनः असदृशं कुदीहि हीनं वापि अधिकं वापि हास्यतां याति असौ जनः, तत् गम्यताम् इति वायसः आह। भो हिरण्यक, एषः अहं तव दुर्गद्वारे उपविष्टः, यदि त्वं मैत्रीं न करोषि ततः प्राणमोक्षणं तव अग्रे करिष्यामि, प्रायोपवेशनम् अथवा प्रायोपवेशनम् इत्युक्ते हङ्गर् स्ट्रैक्, किमपि खादित्वा मरणमेव प्राप्नोमि इति प्रायोपवेशनं मे स्यात् इति हिरण्यकः आह। हिरण्यकः आह, भोः त्वया वैरिणा सह कथं मैत्रीं करोमि? उक्तं च वैरिणा नहि सन्दध्यात्, नहि सन्दध्यात्, सन्धानं न कुर्यात्, सुश्लिष्टेनापि सन्धिना इत्युक्ते प्रामिसेस्, शपथैः यत् सन्धिः भवति तत् सर्वं न कर्तव्यं। सुतप्तमपि पानीयं शमयति एव पावकम्, उष्णजलमपि पावकं शमयति। जलम् अग्निः एतौ द्वौ परस्परविरोधिनौ इति, परस्परं नाशयतः इति। वायसः आह, काकः आह, भोः त्वया सह दर्शनमपि नास्ति, कुतः वैरं? परस्परपीडनमेव नास्ति, दर्शनमेव नास्ति, वैरं कुतः इति वदति। तत् किम् अनुचितं वदसि? हिरण्यकाः द्विविधं वैरं भवति, सहजं कृत्रिमं च। तत् सहजवैरी त्वम् अस्माकम्, उक्तं च कृत्रिमं नाशमभ्येति वैरं द्राक् कृत्रिमैः गुणैः, प्राणदानं विना सहजं वैरं न याति क्षयम्। वायसः आह, भोः द्विविधस्य वैरस्य लक्षणं श्रोतुमिच्छामि। एतत् द्विविधस्य वैरस्य लक्षणं किञ्चित् विशदीकरोतु इति, विवरणं करोतु। तत् कथ्यताम्। तदानीं हिरण्यकः भोः कारणेन निर्वृत्तं यत् कृतं तत् कृत्रिमं भवति, तत् तद् अर्होपकार करण, तत् तत् अर्ह उपकार करणात् गच्छति, कृत्रिमं वैरं निर्गच्छति, स्वाभाविकं तु पुनः कथमपि न गच्छति इत्युक्ते सहजवैरं कथमपि न गच्छति। तद् यथा नकुलसर्पाणां शष्प भुक् नखायुधानां जल अग्नयोः जलवन्योः देवदैत्यानाम् इत्युक्ते देवता असुराणाम् इति सारमेयमार्जाणां शुनकबिडालानाम् इति अर्थः। ईश्वरदरिद्राणां सपत्नीनां सिंहगजानां लुब्धकहरिणानां श्रोत्रियभ्रष्टक्रियाणां मूर्खपण्डितानां पतिव्रता कुलटानां सज्जनदुर्जनानाम् एतत् सर्वम् अत्र सहजशत्रुत्वं भवति इति। न कश्चित् केनापि व्यापादितः तथापि प्राणान् सन्तापयन्ति। वायसः भोः एतत् सर्वम् अकारणं वदति भवान्, अकारणमेतत् श्रूयतां मे वचनं। कारणात् एव मित्रतां याति, कारणात् एव शत्रुतां याति, तस्मात् मित्रत्वमेव अत्र योज्यं, वैरं न धीमता। तस्मात् कुरु मया सह समागमं मित्रधर्मार्थं। हिरण्यकाः भोः श्रूयतां नीतिसर्वस्वम्, अत्र नीतिसारं श्रूयतां। सकृत् इत्युक्ते एकवारं दुष्टं यः करोति तस्य पुनः सन्धातुम् इच्छति, मैत्री कर्तुम् इच्छति चेत् स मृत्युम् उपगृह्णाति, मृत्युं मध्ये गच्छति यथा गर्भम् अश्वतरी यथा इति एकं कथाम्। अथवा गुणवान् अहं न मे कश्चित् वैरयातनां करिष्यति, एतदपि न सम्भाव्यं, तथापि न चिन्तनीयं। यतोहि सिंहो व्याकरणस्य कर्तुरहरत् प्राणान् प्रियान् पाणिनेः मीमांसाकृतम् उन्ममात सहसा हस्ति मुनिं जैमिनीं छन्दो ज्ञाननिधिं जघान मकरः वेलतटे पिङ्गलम् अज्ञानावृतचेतसाम् अतिरुषां कोऽर्थस्तिरश्चां गुणैः। एवं वयं दृष्टवन्तः एतदपि पूर्वं। वायसः अस्ति एतत् तथापि श्रूयताम् उपकाराच्च लोकानां निमित्तात् मृगपक्षिणां भयालोभाच्च मूर्खाणां मैत्री स्यात् दर्शनात् सतां, दर्शनात् एव सतां मैत्री। मृद्घट इव सुखभेद्यः दुस्सन्धानश्च दुर्जनः भवति, सुजनस्तु कनकघट इव दुर्भेदः सुकरसन्धिश्च। इक्षोरग्रात् क्रमशः पर्वणि पर्वणि यथा रसविशेषः तद्वत् सज्जनमैत्री विपरीतानां तु विपरीता। तथा च आरम्भगुर्वी क्षयिणी क्रमेण लघ्वी पुरा वृद्धिमती च पश्चात् दिनस्य पूर्वार्ध परार्ध भिन्ना छाया इव मैत्री खलसज्जनानां तत् साधुरहम् अपरं त्वां शपथादिभिः निर्भयं करिष्यामि। साः न मे अस्ति ते शपथैः प्रत्ययः, उक्तं च शपथैः सन्धितस्यापि न विश्वासं व्रजेत रिपोः, श्रूयते शपथं कृत्वा वृत्रः शक्रेण सूदितः, न विश्वासं विना शत्रुः देवानामपि सिद्ध्यति, विश्वासात् त्रिदशेन्द्रेण दितेर्गर्भः विदारितः, अन्यच्च बृहस्पतेरपि प्राज्ञः तस्मात् नैव अत्र विश्वसेत्, य इच्छेत् आत्मनः वृद्धिम् आयुष्यं च सुखानि च। तथा च सुसूक्ष्मेण अपि रन्ध्रेण प्रविश्य आभ्यन्तरं रिपुः नाशयेच्च शनैः शनैः पश्चात् प्लवं सलिलपूरवत्। न विश्वसेत् अविश्वस्ते विश्वस्तेऽपि न विश्वसेत्, विश्वासात् भयमुत्पन्नं मूलान्यपि निकृन्तति, न वध्यते हि अविश्वस्तः दुर्बलोऽपि बलोत्कटैः, विश्वस्ताश्च आशु वध्यन्ते बलवन्तोऽपि दुर्बलैः। सुकृत्यं विष्णुगुप्तस्य मित्राप्तिः भार्गवस्य च बृहस्पतेः अविश्वासः नीतिसन्धिस्त्रिधा स्थितः। एतत् समापयामः शीघ्रमेव। तथा च महता अपि अर्थसारेण यो विश्वसिति शत्रुषु भार्यासु सुविरक्तासु। तदन्तं तस्य जीवितं। तत् श्रुत्वा लघुपतनकोऽपि निरुत्तरश्चिन्तयामास, अहो बुद्धिप्रागल्भ्यम् अस्य नीतिविषये, अथवा अथ एव अस्य उपरि मैत्रीपक्षपातः। सः आह, भो हिरण्यक, सतां साप्तपदं मैत्रीमित्याहुः विबुधा जनाः, तस्मात् त्वं मित्रतां प्राप्तः, वचनं मम तच्छृणु। दुर्गस्तेनापि त्वया मया सह नित्यमेव आलापः गुणदोषसुभाषितगोष्ठीकथाः सर्वदा कर्तव्याः, यदि एवं न विश्वसिषि। तत् श्रुत्वा हिरण्यकोऽपि व्यचिन्तयत्, विदग्धवचनोऽयं दृश्यते लघुपतनकः सत्यवाक्यश्च, तद् युक्तम् अनेन मैत्रीकरणम्। परं कदाचित् मम दुर्गे चरणपातोऽपि न कार्यः। उक्तं च, भीतभीतः पुरा शत्रुः मन्दं मन्दं विसर्पति भूमौ प्रहेलया पश्चात् जारहस्तः अङ्गनास्विव। तच्छ्रुत्वा वायसः, भद्र एवं भवतु। ततः प्रभृति द्वौ तौ अपि सुभाषितगोष्ठी सुखम् अनुभवन्तौ तिष्ठतः, परस्परं कृतोपकारौ कालं नयतः। लघुपतनकः अपि मांसशकलानि मेध्यानि बलिशेषाणि अन्यानि वात्सल्याहृतानि पक्वान्नविशेषाणि हिरण्यकार्थम् आनयति। हिरण्यकोऽपि तण्डुलान् अन्यांश्च भक्ष्यविशेषान् लघुपतनकार्थं रात्रौ आहृत्य तत् कालायातस्य अर्पयति। अथवा युज्यते द्वयोरपि एतत् उक्तं च, ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणं, नोपकारं विना प्रीतिः कथञ्चित् कस्यचित् भवेत्। उपयाचितदानेन यतो देवा अभीष्टदाः, तावत् प्रीतिर्भवेल्लोके यावद्दानं प्रदीयते। वत्सः क्षीरक्षयं दृष्ट्वा परित्यजति मातरं, पश्य दानस्य माहात्म्यं सद्यः प्रत्ययकारकं, यत् प्रभावादपि द्वेषी मित्रतां याति तत् क्षणात्। पुत्रादपि प्रियतरं खलु तेन दानं, मन्ये पशोरपि विवेकवर्जितस्य, दत्ते खलेनु निखिलं खलु येन दुग्धं, नित्यं ददाति महिषी ससुतापि पश्य, किं बहुना प्रीतिं निरन्तरां कृत्वा दुर्भेद्यां नखमांसवत्, मूषको वायसश्चैव गतौ कृत्रिममित्रताम्, एवं स मूषकस्तदुपकाररञ्जितः तथा विश्वस्तः यथा तस्य पक्षमध्ये प्रविष्टः तेन सह सर्वदा एव गोष्ठीं करोति। अस्तु, मङ्गलश्लोकेन। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति ಶಾಂತಿ ಶಾಂತಿ. ಮಹೋದಯ, ಉಗಾದಿ ಹಬ್ಬದ ಶುಭಾಶಯಗಳು ಮಹೋದಯ. ಸರ್ವೇ ಜನಃ ಸರ್ವೇಭ್ಯಃ ಸರ್ವೇಭ್ಯಃ ಶುಭಾಶಯ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. ನಮೋ ನಮಃ. ಧನ್ಯವಾದ. ಶುಭದಿನ.